ओम मुनित्रयं नमस्कृत्य तुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्य अस्माकं क्रमे तत्र 11 पाठः गतपाठः प्रवृत्तः। अस्मिन् 11 पाठे सर्वादौ तावत् वयं किमः कः इति सूत्रस्थं विचारं कृतवन्तः। तत्रापि इमः एव सूत्रं भवतु, किमः कः इति सूत्रं मास्तु, गौरवं भवति इति पूर्वपक्षेण यदुक्तं तस्य कृते तत्र किमः कः इत्येव सूत्रस्य अपेक्षा अस्माभिः उक्ता। तदर्थमुक्तम् अकच् सहितस्याप्ययम् आदेशः, नाम अयं यः आदेशः वर्तते सः अकच् सहितस्यापि भवति इति। अतः किमः कः इत्येव आदेशः वक्तव्यः। इमः इति उक्ते सति तु ककः ककौ ककाः इत्यादीनि अनिष्टानि रूपाणि भविष्यन्ति। तत्सर्वम् अस्माभिः संयुक्ति प्रतिपादितं। तदनन्तरं कः कौकान् इत्यादीनि अन्यानि अपि रूपाणि सर्वशब्दवदेव भवन्ति इति तत्र अन्यानि अपि रूपाणि दृष्टानि। ततः मकारान्तेषु तत्र इदम् इति शब्दविषये विशेषाः अस्माभिः पठितुम् आरब्धाः। तत्र सर्वादौ इदमो मः इति सूत्रं पठितम्। इदमो मस्य मः स्यात् सौ परे तदाद्यत्वापवादः इति तत्र पठितम्। ततः इदोयि पुंसि इति सूत्रं पठितम्। इदमः इदोयि स्यात् सौ पुंसि इति तस्य अर्थः दृष्टः। सोर्लोपः भवति, अयम् इति रूपं सिद्धं भवति। तदाद्यत्वं पररूपत्वं च तत्र भवति इति अस्माभिः दृष्टम्। ततः तत्र अग्रे सूत्रं पठितं दश्च इति। इदमोदस्य मः स्यात् विभक्तौ इति तस्य अर्थः दृष्टः। इमौ इमे इति रूपद्वयं साधितं। ततः त्यादीनां सम्बोधनं नास्ति इति सामान्यतया प्रायेण इति उच्यते। कुतः प्रयोगप्राचुर्यं नास्ति इति कृत्वा क्वचित् काः एव प्रयोगाः तत्र दृश्यन्ते। तदनन्तरं तत्र तृतीया विभक्तेः एकवचने इदं शब्दात् टायां विशेषः कश्चन आरब्धः अनाप्यकः इति। अस्य अर्थः दृष्टः। अककारस्य इदमः इदः अन् स्यात् आपि विभक्तौ इति। तत्र प्रकृते आपि इत्यनेन किं ग्राह्यम् इति सूचितं मूले एव। आप इति टा इत्यारभ्य सुपः पकारेण प्रत्याहारः, सुपः पकारेण अत्र प्रत्याहारः गृह्यते इति। ततः अनेन इति रूपं तत्र सिद्धं भवति। तदनन्तरं तत्र एवम् अनेन इति रूपं वस्तुतः अस्माभिः साधनीयं वर्तते। अस्य सूत्रस्य अर्थविवेचनं यावत् अस्माभिः विमर्शः कृतः। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तदाह अककारस्येत्यादिना आपि इत्यनेन टाप् डाप् चापां ग्रहणं न इत्याह आबित्यादिना टा इत्याकारम् आरभ्य इत्यर्थः।
विभक्तौ इत्यनुवृत्तिसामर्थ्यात् नटाबादिग्रहणम् इति भावः इति। ततः अनेन इति रूपम् अधुना अग्रे साधनीयं वर्तते। एतावान् विषयः अस्माभिः तत्र गतपाठे पठितः। अयम् 11 पाठः हलन्तपुल्लिङ्गप्रकरणस्य सम्पन्नः। अधुना तावत् हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे 12 पाठः भवति तत्र आरब्धः। तत्र किं कथयति अग्रे व्याख्याता इति पश्यामः। कथयति अनेनेति सिद्धिं दर्शयति। इदम् आ इति स्थिते त्यदाद्यत्वम् अर्थात् त्यदादिनामः इत्यनेन मकारस्य स्थाने अकारः भवति। इद आ कथयति पररूपं नाम पररूपत्वं भवति। तदनन्तरं कथयति इदः अनादेशः केन अनाप्यकः अककारस्य इदमः इदः अन् स्यात् इति खलु सूत्रार्थः पठितः। एवं किल। ततः का स्थितिः जायते। इद आ इति खलु स्थितिः आसीत्। तदनन्तरम् इदस्थाने अन् इति आदेशः। अन् आ अर्थात् अन आ इति स्थिते इनादेशे नाम टा स्थाने टाङ्सिंसामिनात्स्याः इत्यनेन इनादेशः भवति। अन इन गुणसन्धिं विधाय अनेन इति रूपं तृतीयाविभक्तेः एकवचने अत्र भवति उपलब्धम्। अग्रे कथयति भ्यामादौ त्यदाद्यत्वे नाम इदम् इत्यस्य मकारस्य अकारः पररूपे च कृते अनाप्यकः इति प्राप्ते नाम अन् अभ्याम् अनाभ्यां तदनन्तरं सुपि चैत्यनेन दीर्घे सति अनाभ्याम् इति स्यात्। परन्तु भ्यामादौ तत्र अनाप्यकः इति नापेक्षितम् इति कृत्वा तत्र विध्यन्तरम् आरभ्यते। कथयति इति प्राप्ते सूत्रमारभ्यते हलिलोपः इति। तत्र अनाप्यकः इति सूत्रसमनन्तरमेव इदं सूत्रं पठ्यते हलिलोपः। सूत्रे 2 पदे स्तः हलि इति एकं पदं सप्तमी विभक्तेः एकवचनान्तं पदं भवति। लोपः इति प्रथमान्तं पदं भवति प्रथमाविभक्तेः एकवचनान्तं च पदं भवति। तत्र उच्यते द्विपदमिदं सूत्रं नैव अत्र आहत्य क्षन्तव्यः आहत्य पदद्वयम् अत्र भवति। व्याख्यात्रा तु उच्यते तत्र आप्यकः इति पूर्वसूत्रादनुवर्तते। एवं खलु न अनाप्यकः इत्यस्मात् सूत्रात् आपि अपि च अकः इत्यनयोः द्वयोः पदयोः गतसूत्रात् अनुवर्तनं भवति। कथयति इदमो मः इत्यतः इदमः इति इदोय पुंसि इत्यतः इद इति अष्टन आविभक्तौ इत्यतः विभक्तौ इति च अनुवर्तते। हलि इति विभक्तिविशेषणं हलि इति विभक्ति इत्यस्य विशेषणं भवति इति कथयति तदादिविधिः अतः तदादिविधिः भवति तदाह अककारस्येति इत्यादिना मूले सूत्रार्थं पश्यामः। अककारस्य इदमः इदः लोपः स्यात् आपि हलादौ नाम टा इत्यतः आरभ्य सुप् एतावत् पर्यन्तं या हलादिः विभक्तिः वर्तते तस्यां परतः तत्र ककाररहितस्य इदं शब्दस्य इद् इति यावान् भागः वर्तते तस्य लोपः भवति। समीचीनम्। ततः तत्र
सूत्रार्थः ज्ञातः। अनेन इति रूपम् अस्माभिः साधनीयं वर्तते। क्षन्तव्यः, आभ्याम् इति रूपम् अस्माभिः साधनीयं वर्तते। इदम् इत्यत्र मकारस्य अकारः पररूपम् इदभ्यां प्रकृतसूत्रेण हलिलोपः इत्यनेन इद इत्यस्य लोपः भवति, अ अवशिष्यते। अभ्यां ततः तत्र सुपि च इत्यनेन दीर्घे सति आभ्याम् इति रूपं सिद्धं भवति। परन्तु इतः पूर्वम् अत्र काचित् सैद्धान्तिकी चर्चा वर्तते। वार्तिकम् अस्माभिः अग्रे पठ्यते। मया गतपाठे परिभाषात्वेन इत्युक्तं, परन्तु अत्र वार्तिकत्वेन निर्देशः दृश्यते। अस्तु, वार्तिकत्वेन एव वयं पठामः। तत्र वार्तिकं भवति इत्थं: नानर्थके लोन्त्यविधिरनभ्यासविकारे। नानर्थके इति सप्तम्यन्तं पदं नैव तथा न। प्रथमं पदमत्र न इत्येव भवति, तत् अव्ययपदं भवति। द्वितीयं पदं भवति अनर्थके, सप्तम्यन्तं पदं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। अलोन्त्यविधिः नाम अलः इति पृथक् पदं स्वीकर्तुं शक्यते। षष्ठ्यन्तम् अन्त्यविधिः, अन्त्यश्च असौ विधिश्च अन्त्यविधिः। प्रथमान्तम् अनभ्यासविकारे, अनभ्यासस्य विकारः अनभ्यासविकारः। तस्मिन् अनभ्यासविकारे न अभ्यासः अनभ्यासः, न अर्थकः अनर्थकः। एवञ्च समस्तपदानामपि विग्रहाः अत्र सुष्ठु अवधारणीयाः, ज्ञातव्याः। समीचीनं। ततः तत्र अग्रे उच्यते नाम वार्तिकस्य प्रयोजनं किम् इति द्रष्टव्यं वर्तते। कथयति, व्याख्याता कथयति, अलोन्त्यपरिभाषया इदः दकारस्य लोपमाशङ्क्य आह। एवं खलु, हरिलोपः इत्यनेन इदः लोपः स्यात् इति खलु उच्यते। तर्हि इदः इति तत्र षष्ठ्यन्तं वर्तते। इदमः यः इत् तस्य लोपः स्यात् इति खलु उच्यते। इदमः यः इद् तस्य लोपः स्यात् इति खलु उच्यते। तर्हि तत्र इदः लोपः अर्थात् इदः इति षष्ठ्यन्तं अनुवृत्तिवशात् तस्यापि षष्ठ्यन्ततया अत्र लाभः जातः वर्तते। अतः इद् इत्यत्र यः अन्त्यः दकारः वर्तते तस्य एव लोपः स्यात्। का स्थितिः तर्हि स्यात्? इ अ भ्याम्, इ अ अनयोः गुणः स्यात्। एभ्याम्, एभ्याम् इति किमपि अनिष्टं रूपं स्यात्, परन्तु रूपं किमपेक्षितम्? आभ्याम्। तच्च कदा सम्भवं? यदा इद् इत्यस्य समग्रस्यापि लोपः भविष्यति। परन्तु अलोन्त्यपरिभाषाकारणात् अत्र इद् इत्यस्य अन्त्यस्य दकारः प्राप्यमाणः वर्तते, यस्तु नापेक्षितः। तदर्थम् अत्र इदं नियमनं क्रियते। समीचीनं। कथयति, नानर्थक इति व्याख्याता। परिभाषायाः पदच्छेदः मया उक्तः एव, अथवा वार्तिकम्। अग्रे कथयति, परिभाषेयम् उपधासंज्ञा सूत्रे स्थिता। नाम वार्तिकत्वेनापि अस्य वचनस्य पाठः दृश्यते, परिभाषात्वेनापि अस्य वचनस्य अस्य वचनस्य पाठः दृश्यते। वस्तुतः यत्किमपि वाक्यं, यत्किमपि वचनं परितः नियमं यदि भाषते अथवा अनियमे नियमकारी भवति, तर्हि तस्य कृते परिभाषा इति कथयितुं शक्यते। परन्तु
विशेषेण वार्तिककृतः एव वचनं यद्भवति तद् वार्तिकम् इति नाम्ना अस्माभिः व्यवह्रियते। परन्तु इदं वचनं तावत् वार्तिकत्वेनापि प्रकृतिग्रन्थे दृश्यमानं वर्तते, नाम निर्देशः यः कृतः वर्तते। किञ्च परिभाषात्वेनापि इदं वचनं तत्र दृश्यते। कथयति इदं शब्दे तर्हि परिभाषायाः अर्थः ज्ञातः खलु। प्रकृतविचारे प्रवेशात् पूर्वम् अस्य अर्थं पश्यामः। अनर्थके अलोन्त्यविधिः न। अनभ्यासविकारे, परन्तु अयं नियमः अभ्यासविकारसम्बन्धः तु नास्ति। एवं किल। अनभ्यासविकारे इत्यस्य प्रयोजनम् अत्रैव कथयिष्यति। सद्यः वयं नानर्थके लोन्त्यविधिः परिभाषायाः एतावन्तं भागम् आदाय आभ्याम् इत्येतदर्थं समन्वयनं कुर्मः। एवं खलु। अतः प्रकृते तत्र अग्रिमः अत्र विषयः श्रोतव्यः। व्याख्याता कथयति ततश्च इद् इत्यस्य ततः पूर्वं कथयति इदं शब्दे इद् इत्यस्य अनर्थकत्वात्, नाम इदम् इति शब्दस्य अर्थकत्वं वर्तते। इदम् इत्यस्य एकदेशः यः वर्तते इद्, तस्य तु अर्थः नास्ति, तस्य तु अनर्थकत्वं वर्तते। कथयति अनर्थकत्वात् तदन्तस्य इति न लभ्यते इति परिभाषा कथयति। न अनर्थके अलोन्त्यविधिः, यत्र सार्थकत्वं वर्तते कस्यचित् शब्दस्य तत्र एव अलोन्त्यविधिः कर्तव्यः, अन्यथा न। कथयति तदन्तस्य इति न लभ्यते। ततश्च कथयति इद् इत्यस्य कृत्सनस्य एव लोपः इति भावः। इदिति निरर्थकः वर्तते, निरर्थके अलोन्त्यविधिः न प्रवर्तते इति परिभाषया अनया नियमनं कृतम्। अतः इदानीम् इद् इत्यत्र यः अन्त्यः वर्तते दकारः, तस्य एव लोपः भवति इति नास्ति। अधुना तत्र समग्रस्यापि इद् इत्यस्य लोपः भवति। समीचीनं। ततः अग्रे तत्र उच्यते अनभ्यासविकारः इत्यनुक्तौ। इदानीम् अनभ्यासविकारः इति कुतः उच्यमानं वर्तते अस्यां परिभाषायाम् अथवा अस्मिन् वार्तिके, तद्विषये अग्रे उच्यमानं वर्तते। नाम अनभ्यासविकारः इति न कथयेम यदि, तर्हि कथयति बिभर्तीत्यादौ भ्रियां मित अर्तिविपर्तयोश्च इति ईत्वं कृत्सनस्यापि अभ्यासस्य स्यात्। द्वित्वे सति समुदायस्य एव अर्थवत्वात्। अत्र एषा पङ्क्तिः इदानीम् अवगन्तव्या। तदर्थं भृञ इति धातोः तत्र रूपं यद्भवति तद्विषये किञ्चित् अत्र अस्माभिः ज्ञातव्यं वर्तते। जुहोत्यादिगणीयः अयं धातुः भवति। भृ धातोः तिप् प्रत्ययः, भृ तिप्। समीचीनं। ततः अग्रे सूत्रम् एकम् इङ्गितं कृतं वर्तते अत्र एकस्य सूत्रस्य भ्रियां मित् इति। कोऽर्थः? भ्रियादीनां त्रयाणाम् अभ्यासस्य इकारः भवति श्लौ सति। नाम आदौ अत्र तिप् प्रत्ययः भवति खलु, प्रक्रिया सम्यक्तया अत्र ज्ञातव्या, तदा एव अत्रत्यः विषयः अवगतः भवति। नाम
भृ इति धातु नाम भृञ इत्यस्यापि भृ इति धातुः भवति, तस्मात् तिप् प्रत्ययः भवति। ततः तत्र तन्नाम मध्ये विकरणप्रत्ययः आगच्छति, शप् तस्य श्लुः भवति, यथा जुहोत्यादिगणस्थः अयं धातुः भवति। तत्र जुहोत्यादिभ्यः श्लुः इत्येव वर्तते सूत्रं। श्लुः अर्थात् अदर्शनम्। तस्य श्लूनाम्ना अदर्शनम् अर्थात् श्लू इति शब्देन अदर्शनं कर्तव्यम् इत्यत्र प्रयोजनं भवति। श्लौ इत्यस्य प्रवृत्तिः यथा स्यात् तदर्थं नाम धातोः द्वित्वं भवति इति भावः। भृ भृ ततः अपि पूर्वम् अत्र धातोः गुणः भवति। भृ इत्यत्र यः ऋवर्णः वर्तते तस्य गुणः भवति। ऋवर्णस्य अर् इति भवति सार्वधातुकार्धधातुकयोः इत्यनेन। अतः भर् इति जायते। भर् इत्यस्य द्वित्वं भर् भर् ति। श्लौ परतः अस्ति एव, श्लुः परतः अस्ति एव। श्लुः यद्यपि अदर्शनम् एव, सः न दृश्यते, परन्तु विकरणप्रत्ययः आगतः तस्य श्लुः विहितः, अतः सः श्लुः तत्र विद्यमानः वर्तते। यद्यपि तस्य राहोः शिरोवत् अस्तित्वं नास्ति, तथापि तस्य तत्र अन्तर्भावः चिन्त्यते। सम्यक्। भर् भर् ति हलादिशेषः। भ भर् ति अभ्यासकार्यम्, अभ्यासे चर्चा। भकारस्य बकारः आगच्छति, तदभ्यासकार्यं सर्वमपि तिङन्तप्रकरणे पठिष्यते। अतः ब भर् ति सम्यक् कथयति। भ्रियां मित अर्तिविपर्तयोश्च इति सूत्रद्वयेन इत्त्वम्, एवं खलु। भ्रियां मित इत्यस्य सूत्रार्थः उक्तः एव। अर्तिविपर्तयोश्च कथयति अभ्यासस्य इकारः अन्तादेशः स्यात् श्लौ परतः अर्ति विपर्ति इत्येतयोः, तद् नियमनाय उच्यते। वस्तुतः अत्र भ्रियां मित् इत्यनेन एव अस्माभिः सद्यः इत्त्वम् इति चिन्तनीयम्। अर्तिविपर्तयोश्च इति सूत्रम् अत्र किमर्थं स्मृतम् अथवा अग्रे अस्य किं प्रयोजनमिति अनुपदमेव स्फुटीभविष्यति। तर्हि भ्रियां मित् इत्यनेन सूत्रेण तत्र हलादिशेषानन्तरं ब भर्ति इति खलु स्थितिः लब्धः अस्ति अस्माकं सविधे। तत्र अभ्यासस्य इत्त्वं विधीयते, अर्थात् बकारात् परतः यः इकारः वर्तते खलु तस्य स्थाने इत्त्वं भवति। का स्थितिः जायते? बिभर्ति बिभर्तिः इति रूपं सिद्धं भवति। समीचीनम्। इति तु रूपसिद्धिः। अस्माकं विचारः कः वर्तते, कथयति पश्यन्तु अग्रे। इति इत्त्वं कृत्सनस्यापि अभ्यासस्य स्यात्, नाम नानर्थके अलोन्त्यविधिः इति यदि नोच्येत्, नाम इति परिभाषायाम् अनभ्यासविकारे, अनर्थके लोन्त्यविधिः अनभ्यासविकारे इति यदि न कथयामः, न अभ्यासविकारे, नाम अभ्यासविकारे तत्र अलोन्त्यविधेः निषेधः न प्रवर्तते, न अनर्थके अलोन्त्यविधिः, तर्हि प्रकृते अपि यथा अस्माभिः इद् इत्यस्य कृत्सनस्य अर्थात् समग्रस्यापि स्थाने तत्र लोपः विहितः, लोपादेशः विहितः, तद्वत् प्रकृते अपि अस्य समग्रस्य अभ्यासस्य स्थाने बरूपः यः अभ्यासः वर्तते तस्य स्थाने इत्त्वं स्यात्। तर्हि बिभर्ति इति रूपं न स्यात्, परन्तु इभर्ति इति रूपं स्यात्।
इभर्ति इति तु अनिष्टं रूपं वर्तते, रूपं तु बिभर्ति इत्येव अपेक्षितं वर्तते, वा न वा? तर्हि तत्र अनभ्यासविकारे इत्युच्यते। अर्थात् नानर्थके लोन्त्यविधिः इति यदुक्तं तद् अभ्यासविकारप्रसङ्गे गम्यमाने न प्रवर्तते इति भावः। कथयति अग्रे व्याख्याता, कृत्सनस्यापि अभ्यासस्य स्यात् कः इकारादेशः इति भावः। अपेक्षितः कस्य? ब इत्यत्र अन्त्यः यः अकारः वर्तते तस्य एव इत्थम् अपेक्षितम्। एवं खलु? तर्हि अयम् अभ्यासस्य यः ब इति वर्तते, अभ्यासः नाम कः इत्यपि भवन्तः अत्र सूक्ष्मतया अथवा संक्षेपेण जानीयुः एव। द्वित्वं यस्य क्रियते तस्य पूर्वं यः भवति, तस्य प्रथमः खण्डः यः भवति तस्य अभ्यासः इति नाम भवति। तत्र श्लौ इत्यनेन द्वित्वं कृतं खलु, अतः पूर्वोऽभ्यासः इत्यनेन सूत्रेण तयोः द्वयोः मध्ये यः पूर्वः भवति तस्य अभ्याससंज्ञा भवति। सम्यक् कथयति, द्वित्वे सति समुदायस्य एव अर्थवत्वात्। नाम यदा द्वित्वं कृतं तदा द्वित्वसमुदायस्य, द्वित्वसमूहस्य एव अर्थवत्वं तत्र भवति। द्वित्वसमुदायस्य एकदेशः यः वर्तते, अर्थात् प्रथमः अभ्यासः, तस्य स्वतन्त्रस्य यः कोऽपि अर्थो न भवति, सः निरर्थकः एव। द्वित्वानन्तरं यावत्तु सः एकः तावत्तु तस्य स्वातन्त्र्येण अर्थः गृहीतुं शक्यः। परन्तु यदा तस्य द्वित्वं विहितं तदा द्वित्वसमुदायस्य एव अर्थवत्वं भवति। यतोहि क्रियापदं यद् वर्तते बिभर्ति, तत्र अस्माभिः बि इति अभ्यासद्वारा एव कस्यचन अर्थस्य निर्णयः कर्तुं न शक्यते। अथवा भर्ति इति द्वित्वकरणानन्तरम् उत्तरखण्डं यत् तत्र वर्तते भर् इति, तेन एव अर्थनिर्णयः कर्तुं शक्यते इति नास्ति। यदा द्वित्वसहितं क्रियापदम् अस्माकं सविधे लभ्यते बिभर्ति इति, तस्य समग्रस्य द्वित्वसहितस्य एव क्रियापदस्य अर्थवत्वं भवति। अतः द्वित्वं तु यदा कृतं तदा तस्य केवलः अभ्यासः अर्थवान् न भवति, अनर्थकः भवति। अतः ततः अस्यां परिभाषायां यदि अनभ्यासविकारे नाम न अभ्यासविकारे, अभ्यासस्य विकारः कः अस्ति अत्र? अभ्यासस्य विकारः वर्तते तस्य अन्त्यस्य स्थाने इकारादेशः। अस्य अन्त्यस्य अकारस्य स्थाने इकारादेशत्वेन परिवर्तनम् एव कश्चन विकारः अत्र वर्तते, विकृतिः। नाम यथा तस्य प्रकृतिः आसीत् तथा न स्थिता, तत्र किञ्चन परिवर्तनम् आगतम् अथवा परिवर्तनं जायमानं वर्तते, सा विकृतिः इत्येव अथवा विकारः इति। सम्यक्। तर्हि यदि नाम अनभ्यासविकारे इति नोच्येत, तर्हि अत्र अभ्यासस्य विकारे गम्यमाने अपि केवलस्य अभ्यासस्य निरर्थकत्वात् अत्रापि समग्रस्य अभ्यासस्य स्थाने इत्थं स्यात् इति भावः। अतएव स्पष्टतार्थं तत्र उक्तं द्वित्वे सति समुदायस्य एव अर्थवत्वात्। अतः वार्तिके एतेन निषेधेन अनभ्यासविकारे अथवा परिभाषायाम् एतेन निषेधेन तत्र इदम् अस्माकं नाम बिभर्ति इति प्रयोगे अभ्यासः यः ब तस्य अन्त्यस्य एव स्थाने तत्र इत्थं भवति, न तु समग्रस्यापि निरर्थकस्य ब इत्यस्य स्थाने। अतः अभ्यासविकारभिन्नं यत् स्थलं वर्तते, यथा इद् शब्दस्य इदमः इद् इत्यस्य लोपः इत्याख्यः आदेशः, तत्र तु अलोन्त्यनियमः बाधितः भविष्यत्येव।
तत्र तु समग्रस्य स्थाने एव भविष्यति, यतोहि तत्र अभ्यासविकारविषयः नास्ति इति सुष्ठुतया एषा परिभाषा अत्र एव अस्माभिः अवधारणीया। यतोहि शास्त्रे अग्रे बहुत्र एतां परिभाषाम् आश्रित्य बहूनि कार्याणि अस्माभिः कर्तव्यानि भविष्यन्ति। अतः अत्रैव यदि सम्यक्तया पठ्येत तर्हि सरलता काचित् भवति इति अयं सिद्धान्तः कश्चन उक्तः। तर्हि एतावता नूतना परिभाषा अस्माभिः ज्ञाता। किञ्च तत्र इद् इत्यस्य समग्रस्यापि लोपः भवति, अ इति अवशिष्यते तथा भ्यां परतः भवति इत्यपि अस्माभिः ज्ञातम्। आभ्याम् इत्यस्य रूपसिद्धिः यद्यपि मया सामान्येन उक्ता एव, तथापि अत्र सन्ति केचन विचाराः अन्येपि। तान् विचारान् अपि वयम् अधुना अग्रे शृणुमः। कथयति व्याख्याता। हलिलोपः इत्यत्र लोपग्रहणम् अपनीय हल्यश् इत्येव सूत्रयितुम् उचितम्। सूत्रकारं शिक्षते व्याख्याता अस्माकं यद्भोः हलिलोपः इति सूत्रापेक्षया हल्यश् इत्येव वदतु, लाघवं भवति। कश्चन विचारः, मुनिः तु स्वतन्त्रः तस्य सूत्रकथने सूत्ररचने। कथयति लोपग्रहणम् अपनीय, नाम लोपग्रहणम् अपाकृत्य हल्यश् इत्येव वक्तव्यं। कुतः कथयति, शित्वात् इदः कृत्स्नस्य आदेशे। हल्यश् इति सूत्रं यदि क्रियेत तर्हि कः अर्थः? हलिपरतः इदमः यः इद् तस्य अश् इति आदेशः भवति, वा न वा? अतः तत्र अनेकाल् षित्सर्वस्य इत्यनेन तत्र इद् इत्यस्य स्थाने सर्वादेशः भविष्यति। षित्वात् सर्वादेशः भविष्यति। अश् इति षित् वर्तते, अतः तस्य यः अ वर्तते तस्य अ इत्यस्य समग्रस्य इद् इत्यस्य स्थाने प्रवृत्तिः लप्स्यते। तर्हि का स्थितिः जायते? नाम इद् इत्यस्य स्थाने एव खलु आदेशः कृतः। अन्यः अ तु एवमेव अवशिष्टः वर्तते। अन्यः अ कथं लब्धः? तदेव मकारस्य अस्माभिः तदाद्यत्वं कृतं, तदनन्तरं तत्र पररूपं कृतं, पररूपविधानानन्तरं द्वितीयः अ इति लब्धः वर्तते। ततः इद् इत्यस्य स्थाने अपि अश् इति आदेशः कृतः। अतः तत्र अनयोः पररूपं भविष्यति, अ इत्येव लप्स्यते। अभ्यां दीर्घे कृते आभ्याम् इति रूपं सिद्धं भविष्यति। तदेव व्याख्यात्र उच्यमानं वर्तते। शित्वात् इदः कृत्स्नस्य अकारे पररूपे सुपि च, नाम सुपि च इत्यनेन दीर्घं करिष्यामः इति दीर्घे आभ्याम् इत्यादिसिद्धेः। आभ्याम् इत्यस्य सिद्धिर्जायते, इदं रूपं तत्र सिद्धं भवति इति भावः। समीचीनं। ततः अग्रे कथयति। इदं नाम व्याख्यातुः स्वकीयम् अभिमतं युक्तिः अस्ति, वक्तुं शक्यते, युज्यते भवतः युक्तिः। तथापि प्रकृते सूत्रकारेण यथा सूत्रं पठितम् अस्माभिः तु तथैव गृहीत्वा तत्र समन्वयनं कर्तव्यं भवति। भवतः कृते सूत्रकाराय शिक्षादानाय धन्यवादाः। अर्थात् सम्यक् कर्तुं शक्यते, तत्र दोषः नास्ति। एवं प्रकारान्तरेण अपि यदि कथयति स्म तर्हि सम्यक् भवति स्म। परन्तु इति वक्तुम् उचितम् इति, तर्हि सूत्रकारेण किम् अनुचितं कृतं वा? तथा एतादृशशब्दाः
सूत्रकाराय न कथा न वक्तव्याः इति सुवचम् इति वा कथनीयं नाम अथवा सरलं वचनम् अथवा सरलं वचनं भवेत् इतोपि इति वा कथनीयम् औचित्यम् अनौचित्यम् इति अस्माभिः ऋषये न बोधनीयम् अस्तु भवतु नाम अग्रे गच्छामः इदानीम् अत्रैव केचन विचाराः वर्तन्ते आभ्याम् इति रूपम् इतोपि न सिद्धं वर्तते मूले तु आभ्याम् इति रूपम् अग्रिमं सूत्रं पठित्वा साधयिष्यते यतोहि ततः पूर्वं काचित् अन्यापि व्यवस्था तत्र अस्माभिः ज्ञातव्या वर्तते सा च अन्या व्यवस्था का अस्ति तद् अस्माभिः इदानीम् अग्रे पठनीयं व्याख्याता तत्र अवतरणिकां बध्नाति अथवा उपस्थापयति कथयति ननु इदं भ्याम् इति स्थिते त्यदाद्यत्वे एवं खलु अर्थात इद अभ्याम पररूपे अर्थात इदभ्याम इदो लोपे अर्थात हलिलोपः अभ्याम इति खलु स्थितिः लब्धा तदेव कथयति इदो लोपे च कृते अभ्याम इति स्थिते अङ्गस्य अकारात्मकत्वात् इदानीम् अङ्गं कियदवशिष्टम् अरूपं तावदेव कथयति अदन्तत्वाभावात् एवं किल सुपि च इत्यस्य सूत्रस्य अर्थः कः अदन्तात् ञयादौ सुपि परतः तस्य अदन्तस्य दीर्घः भवति अकारान्तस्य दीर्घः भवति परन्तु प्रकृते तु अ इत्येतावानेव शब्दः अवशिष्टः वर्तते सः तु स्वयमेव एकः वर्तते तस्य अदन्तत्वं कथं तत्र तु अस्य अकारस्य अन्ते यः कोऽपि वर्णः अथवा यत्किमपि वर्णान्तरं न दृश्यते यथा राम अदन्तम् अस्ति अङ्गीकुर्मः तस्य अन्ते अकारः वर्तते प्रकृते अन्ते किम् अस्ति किमपि नास्ति खलु एकः एव वर्णः वर्तते इति चेत् एषा व्यवस्था अस्माभिः पूर्वं पठिता वर्तते व्यपदेशिवद्भावविषये अस्माभिः पूर्वं चर्चा कृता वर्तते तादृशी एव एषा अपि काचित् अत्र चर्चा वर्तते परन्तु सूत्रमाध्यमेन इदम् अस्माभिः पठ्यमानं वर्तते इति तु विशेषः सम्यक् कथयति अभ्याम् इति स्थिते अङ्गस्य अकारात्मकत्वात् नाम अङ्गं केवलम् अरूपमेव वर्तते अदन्तत्वाभावात् अतः अकारः अस्य अन्ते न दृश्यते अयं तु स्वयम् एकः एव अकारः वर्तते कथं सुपि च इति दीर्घः नाम सुपि च इत्यनेन दीर्घः अत्र कथं वा भवितुम् अर्हति इत्यतः आह अतः कथयति किं कथयति आद्यन्तवदेकस्मिन् सूत्रे पदपरिचयः आदौ प्राप्तव्यः आद्यन्तवत् इति एकं पदं भवति औज्जयपदम् इदं भवति एकस्मिन् इति एक इति सर्वनामशब्दस्य सप्तमी विभक्तेः एकवचनान्तं पदं भवति तत्र आदिश्च अन्तश्च आद्यन्तौ तयोः इव नाम आद्यन्तयोः इव आद्यन्तवत् वति प्रत्ययः अत्र क्रियते तेन तुल्यं क्रिया चेद्वतिः तत्र तस्येव इति इत्यादीनि उदाहरणानि अस्माभिः अग्रे पठिष्यन्ते क्षन्तव्यः सूत्राणि अग्रे पठिष्यन्ते
यैः तेन तुल्यम् एतादृशेषु अर्थेषु तेन तुल्यं क्रिया चेत् एतादृशेषु अर्थेषु वतिप्रत्ययः भवति। वतिप्रत्ययान्ताः अव्ययशब्दाः भवन्ति अथवा अव्ययानि भवन्ति वतिप्रत्ययान्तानि। तदपि अग्रे अचिरेण नाम काचित् स्पष्टता अव्ययप्रकरणे भविष्यति। काचिच्च स्पष्टता तत्र अस्माकं तद्धितप्रकरणे भविष्यति। समीचीनम्। आं तर्हि प्रकृते सूत्रस्य अर्थः ज्ञातव्यः वर्तते। तत्र किं कथयति व्याख्याता इति अवधानं वर्तते कर्तव्यम्। कथयति आदित्वात् नैव आदित्व अन्तत्वयोः नित्यम् अन्यसापेक्षत्वात्। आदौ आदित्वं यद् वर्तते अन्त्यत्वम् अन्तत्वं यद् वर्तते तयोः एव अर्थः ज्ञातव्यः अस्याः पङ्क्तेः अर्थज्ञानाय। न विद्यते कश्चन यस्मात् पूर्वं सः आदिः भवति। एवं खलु? प्रथमं यस्य स्थानं तस्मात् पूर्वं यत्किमपि नास्ति तस्य आदिः तस्मिन् च आदित्वं भवति। एवमेव न विद्यते यस्मात् परं किमपि तत् अन्तं भवति। अन्तिमं यद् भवति तत् अन्तं भवति। सम्यक् कथयति आदित्व अन्तत्वयोः नित्यं सापेक्षत्वात्। अर्थात् अनयोः सापेक्षत्वं वर्तते नाम अपेक्षासहितम् एतद्द्वयमपि भवति। अयम् आदिः इति निर्णेतव्यं यदि तर्हि तत्र अन्ये अपेक्षिताः वर्तन्ते ये तस्मात् अनन्तरं भवन्ति। राम इति शब्दे र इति आदिः वर्तते इति कथं निर्णेतुं शक्यते? यतोहि तत्र तस्मादनन्तरं कश्चन वर्णः वर्तते तस्मादनन्तरं ततः अनन्तरं ततः अनन्तरम्। अतः अयम् आदित्वं भजते। यदि रेफः एकः एव तर्हि सः आदिः वा अन्तः अन्त्यो वा इति वयं न वक्तुं शक्नुमः। अतः आदित्वकथनाय नित्यतया सापेक्षत्वं भवत्येव। नाम अन्येषां वर्णानां ये वर्णाः तस्मात् अनन्तरं विद्यन्ते न केवलं वर्णानाम् एव विषये अन्यत्रापि ज्ञातव्यम्। अनन्तरं ये वर्तन्ते वर्णाः तेषां विषये अपि इत्थमेव क्षन्तव्यः। तेषां वर्णानां तत्र अपेक्षा वर्तते। अतः यः आदिः इति निश्चेतव्यः सः सापेक्षः भवत्येव। एवं खलु? एवमेव अन्त्यः यदि निश्चेयः अयम् अन्तिमः वर्तते अन्ते तिष्ठति तर्हि तस्यापि सापेक्षत्वं वर्तते। तस्मात् पूर्वं केचन अपेक्षिताः तदा एव निर्णेतुं शक्नुमः आम् एषः अन्तिमः वर्तते, अन्यथा न सम्भवति। सम्यक् कथयति आदित्वात् क्षन्तव्यः आदित्व अन्तत्वयोः अन्तत्योः क्षन्तव्यः पुनः पठामि आदित्व अन्तत्वयोः नित्यम् अन्यसापेक्षत्वात्। नाम नित्यतया अन्येषां केषाञ्चन तत्र अपेक्षा भवत्येव। अपेक्षासहिताः सापेक्षाः अपेक्षासहितं सापेक्षम् इदं भवत्येव। आदित्वमपि अन्तत्वमपि कथयति एकस्मिन् तत्प्रयुक्तकार्याणाम् अप्राप्तौ। नाम कश्चन एकः एव वर्तते तस्मिन् तत्प्रयुक्तकार्याणां। तत्प्रयुक्त नाम तच्छब्देन किं ग्राह्यम् अत्र? नाम आदित्वप्रयुक्तकार्यं वा अन्तत्वप्रयुक्तकार्यं वा
अन्तत्वप्रयुक्तकार्यम् अस्माकं सविधे उपलब्धं वर्तते सुपि च। यतोहि तेन अकारस्य दीर्घः न क्रियते, परन्तु अदन्तस्य दीर्घः क्रियते। समीचीनं। तदेव कथनेनास्ति तत्प्रयुक्तकार्याणाम् अप्राप्तौ तत्प्राप्त्यर्थमिदम् आरभ्यते। यत्र एकः एव वर्णः लब्धः वर्तते तत्र कथञ्चित् आदित्वातिदेशः भवतु, अथवा अपेक्षानुसारम् अन्तत्वातिदेशः भवतु, अथवा तस्य आदित्वं सम्पद्येत अन्तत्वं सम्पद्येत, तदर्थम् इदम् आरभ्यते। नाम इदं सूत्रम् आरभ्यते आद्यन्तवदेकस्मिन् इति। समीचीनं। कथयति अग्रे, एकशब्दः असहायवाची। अत्र एकशब्दः नाम संख्यावाचकः इति न, असहायवाची। नाम सः एकाकी एव, तेन सह अपरः यः कोऽपि नास्ति। कुतः एतादृशोऽपि अर्थो भवति वा? कथयति, एके मुख्यान्यकेवलाः इत्यमरः। नाम एकशब्दः मुख्यशब्दे अपि भवति, अन्यशब्दे अपि भवति, केवलार्थे अपि भवति। केवलः एकः एव, असहायः, तेन सह अन्यः कोऽपि नास्ति। कथयति, सप्तम्यन्तात् तत्र तस्येव इति वतिः। नाम तयोः इव, नाम आद्यन्तयोः इव इत्यस्मिन् अर्थे तत्र तस्य इव इत्यनेन सूत्रेण वतिप्रत्ययः भवति। तदिदञ्च सूत्रम् अस्माभिः तद्धिताधिकारे पठिष्यते। सम्यक्। अतः तत्र आद्यन्तवत् इति अव्ययं भवति इति सिद्ध्यति। परिचाययन् अस्ति अधुना सूत्रम्। अग्रे कथयति, एकस्मिन्नित्युपमेये सप्तमी दर्शनात्। नाम प्रकृते तत्र तस्य इव इति अर्थः यदा उपस्थितः तदा तत्र उपमानोपमेयभावः अपि उपस्थितः भवति। यतोहि उपमानोपमेयार्थवाचकः एषः इव इति शब्दः अथवा इव इति अव्ययं भवति। अतः कथयति, एकस्मिन् इति उपमेये सप्तमी दर्शनात्। आद्यन्तवत् एकस्मिन् इत्यत्र या सप्तमी वर्तते सा सप्तमी उपमेयार्थे उक्ता वर्तते इति भावः। एवं खलु? तर्हि उपमानत्वं किं भजते? आद्यन्तवत्वम् अथवा अन्तवत्वं। तदिदं सर्वमपि अग्रे तदेव काचित् स्पष्टता समासान् पठित्वा भविष्यति, काचिच्च स्पष्टता तद्धिताधिकारे तत्र तस्येव इति सूत्रं पठित्वा भविष्यति। सम्यक्। अग्रे कथयति, वतिश्च द्वन्द्वान्ते श्रूयमाणत्वात्। यतः आदि अन्त अनयोः द्वन्द्वः आदौ खलु कृतः अस्माभिः। आदिश्च अन्तश्च आद्यन्तौ तयोः इव आद्यन्तवत्। कथयति, वतिश्च द्वन्द्वान्ते श्रूयमाणत्वात् प्रत्येकं सम्बध्यते। तत्र एकः न्यायः, प्रसिद्धः न्यायः, द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते। एवं खलु? तस्य प्रत्येकं सम्बन्धो भवति इति। एवं वा न वा? तर्हि प्रकृतिद्वन्द्वस्य अन्ते कः वर्तते? वति वर्तते। तर्हि तस्य सम्बन्धः
आदिशब्देन सह अपि वर्तते, अन्तशब्देन सह अपि वर्तते। सम्यक् कथयति। तदाह अपि च मया यः न्यायः अधुना उक्तः, द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकम् अपि सम्बध्यते इत्यस्य न्यायस्य चर्चा अग्रिमेषु प्रकरणेषु अपि अस्माभिः करिष्यते। समीचीनं। कथयति। तदाह किमाह एकस्मिन् क्रियमाणम् आदाविवान्तः इव इति स्यात्। तत्र मूलसूत्रार्थं पश्यन्तु। एकस्मिन् क्रियमाणं कार्यं नाम एकम् आदाय एव यत्किमपि कार्यम् उच्यमानं वर्तते, यदि यथा अभ्याम् इत्यत्र सुपि च इति उच्यमानं वर्तते, नाम तस्य दीर्घः कर्तव्यः, दीर्घकार्यमत्र कर्तव्यं, परन्तु सः तु एकः एव, अदन्तः नास्ति इति कृत्वा तत्र उच्यते एकस्मिन् क्रियमाणं कार्यम् आदौ इव अन्त इव च स्यात्। एवं खलु। तद् आदौ इव अन्त इव च भवति इति भावः। एवं किल। नाम एतेन तदादित्वमपि सम्पाद्यते, तदन्तत्वमपि सम्पाद्यते। तद् लक्ष्यानुरोधेन अस्माभिः स्वीकर्तव्यं भवति। यत्र तदादित्वस्य विषयः अथवा अपेक्षा, तत्र तदादित्वं ग्राह्यं। यत्र तदन्तत्वस्य विवक्षा, तत्र तदन्तत्वं ग्राह्यम्। आदित्वस्य यदि अपेक्षा अस्ति तर्हि अयम् अकारः एव स्वस्य आदिः वर्तते इति तत्र अतिदिश्यते अथवा इति तत्र चिन्त्यते। अस्ति एकः एव अकारः, तथापि यत्र अन्तत्वस्य अपेक्षा वर्तते तत्र अयम् अकारः एव स्वस्य अन्ते वर्तते इति च। तदेव सूत्रार्थं सरलीकृत्य इतोपि अग्रे कथयन्नस्ति। तदादितदन्तयोः क्रियमाणं कार्यं तदादौ तदन्ते इव च असहायेऽपि स्यादित्यर्थः। एवं खलु। अतः प्रकृते तत्र तदन्तकार्यं प्रकृते अस्माकं सविधे उपस्थितं वर्तते खलु। किं सुपि च तदन्तविधिः न सः अर्थः तत्र लब्धः कः, यत् अदन्तस्य दीर्घः भवति ञयादौ सुपि परतः। एवं खलु अदन्तस्य अङ्गस्य। तर्हि तत्र प्रकृते एकः एव अस्ति इति कृत्वा एतेन सूत्रेण तदन्तत्वं सम्पादितम्। अयम् अतिदेशः वर्तते। द्रष्टुं सः अकारः अथवा अत्र यः अवर्तते सः एकः एव वर्तते, परन्तु अतिदेशबलात् सः एकः एव स्वस्य अन्ते स्वीक्रियते। एतद् भवन्तः तथा बुद्धौ कल्पयितुं शक्नुमः। यथा सङ्गणकम् अथवा दूरदर्शने पश्यामः खलु। कदाचित् तत्र दूरदर्शने एकः जनः भवति अथवा एकः राक्षसः भवति। सः अनुक्षणमेव किमपि तत्र मेजिक् द्वारा अथवा किमपि तत्र सङ्गणकप्रविधिद्वारा तस्य एकः अपरः तत्सदृशः एव भवति तत्र। एवं खलु। न यद्यपि लोकेपि दृश्यते, समानौ एव स्वरूपौ एव दृश्येते। कस्याश्चित् मातुः गर्भात् युगलम् उत्पद्यते, भेदो न भवति दर्शने, समानत्वं दृश्यते। एवं खलु। तथापि अत्र तथा नास्ति। अत्र अस्ति एकः एव, परन्तु तस्य अपरं रूपम् अदृश्यरूपेण कल्प्यते तावदेव। तस्य तदादित्वं वा तदन्तत्वं वा सम्पादनाय इति अतिदेशः अस्ति। यः यथा नास्ति तस्य तथा करणत्वम्। अतिदेशो वा व्यपदेशो वा भवति इति भावः।
एवं करणेन प्रकृते तदन्तत्वं लभ्यते। नाम अयम् अकारः तत्र अन्तवद्भावं समवाप्य स्वस्य अन्ते एव भवति। यः अकारः असहायः नाम एकाकी एव आसीत् सः इदानीं तदन्तत्वं प्राप्नोति। अतः सुपि च इत्यस्य सूत्रस्य प्रवृत्त्यर्थम् अत्र अधुना क्लेशो न भवति। समीचीनम्। अतः तदादितदन्तयोः क्रियमाणं कार्यं तदादौ तदन्त इव स्यात् इत्युक्तं तत्र। सम्यक्। इव च असहायेऽपि स्यात्। असहाये नाम एकस्मिन्नपि स्यात् इति भावः। सम्यक्। इदानीम् अत्र व्याख्याता कांश्चन विचारान् उपस्थापयन्नस्ति अग्रे। कथयति एकस्मिन् किम् नाम एकस्मिन्नेव कुतः? सूत्रे एकस्मिन् इति किमर्थम् उक्तं? तत्र किं स्वारस्यं? कथयति दरिद्रातेः एरच् इति न इति वर्तते। तत्र दरिद्रातिः नाम तत्र दरिद्र इति नामधातुः भवति, अथवा दरिद्रा इति वा स्वीकर्तुं शक्यते। तस्य ष्टिपानिर्देशः अत्र कृतः वर्तते। दरिद्रातिः वस्तुतः नामधातुः दरिद्र दरिद्रा इति वा। यथा कृष्णम् इव आचरति कृष्णति, कृष्ण इव आचरति कृष्णति। नाम्नः अपि धातुत्वं सम्पाद्यते। ततः तत्र तिपां तिङः उत्पत्तिः भवति, लडादीनाम् उत्पत्तिः भवति। तत्सर्वम् अग्रे पठिष्यते। क्विप् प्रत्ययः तत्र क्रियते सनादिः, तस्य सर्वलोपः भवति। कृष्ण इव आचरति कृष्णति, तद्वत् प्रकृते दरिद्र इव आचरति दरिद्रति। तर्हि दरिद्र इति धातुः अथवा स्त्रियां दरिद्रा इति वा धातुः वर्तते। तत्र दरिद्र इत्यत्रापि इकारः वर्तते। नाम यथा अत्र अ इति लब्धः वर्तते तद्वत् प्रकृते इकारः दरिद्र रेफात् परतः इकारः दृश्यते। दरिद्राति इति तु न स्वीकुर्वन्तु, तत्तु ष्टिपानिर्देशः वर्तते, परन्तु दरिद्र इत्यत्र इकारः वर्तते। तस्य सः तत्र यः इकारः वर्तते तत्र आद्यन्तवद्भावः स्यात् यदि एकस्मिन् इति न स्यात्। नाम असहाय नाम एकाकी एव यदि सः भवति तदा एव आद्यन्तवद्भावः। प्रकृते तु इकारः एकाकी असहायः नास्ति। पश्यतु द र पुनः द र अ एतावन्तः वर्णाः तेन सह वर्तन्ते। तेन किं? यदि एकस्मिन् इति नोक्तं तर्हि यः कोऽपि वर्णः यत्र क्वापि तदन्तविधिं प्राप्स्यति अथवा तदन्तत्वं प्राप्स्यति अथवा तदादित्वं प्राप्स्यति। तर्हि प्रकृते अपि एरच् इत्यनेन नाम एकस्मिन् इति यदि नास्ति, एरच् इत्यनेन दरिद्र इत्यत्र यः रेफोत्रवर्ती इकारः वर्तते तस्मात् अच् इति कृतप्रत्ययः स्यात्। कुतः? तदन्तग्रहणात्, इकारान्तात् धातोः अच् स्यात्। दरिद्र इति नाम धातुः अस्ति एव, तत्र विद्यमानस्य इकारात् तत्र अच् स्यात्। यतः चयः जयः इत्यादिषु अस्माभिः श्रुतः। सम्यक्। अच् यदि जातः तर्हि अनिष्टं रूपं निश्चयेन भविष्यति। दरि द्राते रे ईकारानन्तरम् अथवा समग्रधातोः अनन्तरम् अच् तिष्ठेत् दरिद्रः इति अनिष्टं रूपं स्यात् वा न वा? अथवा मध्ये एव यदि तदन्तत्वम् अस्ति तर्हि मध्ये एव इकारात् अकारः स्यात्, गुणः स्यात्, अयादेशः स्यात्। दरयद्रः अथवा दरयद्रं किमपि अनिष्टं रूपं स्यात् अत्र। तत् न भवेत्। एतदर्थम् एकस्मिन् इति वक्तव्यं।
सम्यक्। अत्र सन्ति अन्येपि विचाराः, तान् विचारान् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र एषः 12 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।